सर्वेभ्यो नमांसि। अहम डॉक्टर जितेन्द्र कुमार रायगुरुः केन्द्रीय संस्कृत विश्वविद्यालय श्री सदाशिवपुरे शिक्षाशास्त्र विभागे सहायक आचार्य पदे कार्यरत अस्मि। शिक्षाशास्त्रस्य अध्यापकत्वेन मम अध्यापन अनुसन्धानयोः प्रमुख विषयः शिक्षाशास्त्रे भारतीय ज्ञानपरम्परा राष्ट्रीयशिक्षानीतिः दृष्ट्या च उदीयमानानां समकालिकानां विषयाणां शिक्षा मनोविज्ञानस्य शैक्षिकप्रविधिशास्त्रस्य च अध्ययनम् अस्ति। विशेषतः अधुना शिक्षा मनोविज्ञाने अन्तःशास्त्रीय अनुसन्धाने च नैके विषयाः अनुसन्धानयोग्याः सन्ति, किन्तु साम्प्रतं शिक्षण अधिगमदृष्ट्या संज्ञानात्मक विज्ञानं भावात्मक प्रज्ञा इमोशनल इंटेलिजेंस च इति द्वौ विषयौ अत्यन्त महत्वपूर्णौ स्तः। एतौ द्वौ विषयौ सुतरां शिक्षण अधिगम प्रक्रियां प्रभावयत, किन्तु अद्यतन परिप्रेक्ष्ये एतयोः विषयोः संस्कृतवाङ्मये निहितानां तात्विक अंशानां विश्लेषणं पुनरावलोकनं च कृत्वा कथं शिक्षाक्षेत्रे उपयोगं कर्तुं शक्नुमः इति विषये अत्यन्तम् अध्ययन अनुसन्धानस्य आवश्यकता वर्तते। संज्ञानस्य अध्ययनम् अधुना वैश्विकस्तरे सर्वाधिकमहत्त्वपूर्णेषु अनुसन्धानेषु अन्यतमम् अस्ति। संज्ञानविज्ञानस्य प्रमुखं प्रयोजनम् अस्ति छात्रः कथं जगत् अवगच्छति, ज्ञानं कथम् उपार्जयति, अवधानं कथं निवेशयति, अनुभवान् स्मरति, तार्किकतया कथं चिन्तयति, भाषायाः सम्प्रेषणं कथं करोति, निर्णयान् गृह्णाति, निर्णयान् कथं ददाति, स्वस्य परिवेशस्य च बोधं कथं सम्पादयति इति प्रक्रियाणां वैज्ञानिकम् अध्ययनं भवति संज्ञानात्मकविज्ञानं। समकालीने विद्याक्षेत्रे अधुना वैश्विकस्तरे सर्वाधिकमहत्त्वपूर्णेषु अनुसन्धानेषु अन्यतमम् अस्ति। संज्ञानविज्ञानस्य प्रमुखं यत् कार्यमस्ति तत् अन्तःशास्त्रीय अध्ययनं। यतोहि संज्ञानविज्ञानम् एकम् अन्तःशास्त्रीयं ज्ञानक्षेत्रम् अस्ति, यत्र मनोविज्ञानं, स्नायुविज्ञानं, भाषाविज्ञानं, दर्शनशास्त्रं, शिक्षाशास्त्रम्, आर्टिफिशियल् इंटेलिजेंस, एंथ्रोपोलॉजी च परस्परं समन्वितानि भवन्ति। अतः अत्र मम अभिप्रायः नायं यत् प्राचीनभारतीयविद्वांसः आधुनिकसंज्ञानविज्ञानस्य सम्पूर्णस्वरूपमेव प्रतिपादितवन्तः, अपि तु मम प्रयत्नः अयम् अस्ति यत् संस्कृतवाङ्मये निहितानां संज्ञानप्रक्रियाणां सूक्ष्मचिन्तनम् अन्तःशास्त्रीय अनुसन्धानानां विकासे भारतीयज्ञानपरम्परायाः पुनः प्रतिष्ठापनाय शिक्षकशिक्षायै शिक्षा अनुसन्धानाय च कथं महत्त्वपूर्णं योगदानं समर्थाः सन्ति अस्मिन् विषये अध्ययनं करणीयम्। अतः अहं यद्यपि बहवः विषयाः सन्ति, केवलं संस्कृतवाङ्मये संज्ञानात्मकप्रक्रिया कथं भवति इति अस्मिन् अन्तःशास्त्रीयविषये मम यत् चिन्तनम् अस्ति अत्र सोदाहरणम् उपस्थापयितुम् इच्छामि। वयं जानीमः संज्ञानम् इति शब्दः सम्यक् ज्ञायते इति संज्ञानं व्युत्पत्तिः वर्तते, यस्य सामान्य अर्थः भवति यथार्थरूपेण ज्ञानप्राप्तिः अथवा वस्तुनः सम्यक् अवबोधनं। ज्ञानेन्द्रियैः बाह्यजगतः विषयाः यदा गृह्यन्ते तेषां विषयाणां ग्रहणं, विश्लेषणं, विवेचनं, तर्कनिर्णय च मनः, बुद्धिः, चित्तं, स्मृति च कुर्वन्ति। एषा समग्र मानसिकप्रक्रिया संज्ञानम् इति कथ्यते। आधुनिक मनोविज्ञानदृष्ट्या संज्ञानं नाम मनुष्यस्य ताः मानसिकक्रियाः याभिः स ज्ञानं प्राप्नोति, अनुभवान् व्यवस्थितरूपेण बोधयति, चिन्तनं करोति, निर्णयं गृह्णाति, स्मरणं दत्ते, कल्पनां निर्माति, तर्कशक्त्या च विषयान् विश्लेषयति। अस्याम् अन्तर्गते ज्ञानप्राप्तिः, अनुभूतिः, अवधानं, चिन्तनं, स्मरणं, कल्पना, तर्कप्रक्रिया, निर्णयग्रहणं, समस्यासमाधानं एवं च भावनानां बौद्धिकनियमनं च इत्यादयः प्रक्रियाः समाविशन्ति। भारतीयदृष्ट्या यदि पश्यामः, संज्ञानं केवलं बौद्धिकप्रक्रिया नास्ति,
अपि तु आत्मा मनः बुद्धिः चित्तम् इन्द्रियाणि च एतेषां समन्वितव्यापाररूपेण परिगण्यते। न्याय सांख्य वेदांत योग इत्यादिषु दर्शनेषु संज्ञानस्य स्वरूपं विस्तरेण विवेचितमस्ति। अत्र एकं वदामि, तत्र संज्ञानपदं यत् नास्ति, परन्तु संज्ञानस्य सूक्ष्मविवेचनम् उपलभ्यते। विशेषतः मनः संकल्पविकल्पात्मकं भवति, बुद्धिः निर्णयात्मशक्तिः अस्ति, चित्तं स्मृतिसञ्चयः अस्ति, आत्मा च चेतनतत्त्वम् इति तत्र आचार्यैः स्वीकृतं वर्तते। यद्यपि संज्ञानविज्ञानम् आधुनिकयुगे स्वतन्त्रशास्त्ररूपेण विकसितं, तथापि यस्याः समस्याः जिज्ञासाश्च अद्य परीक्ष्यन्ते ताः नूतनाः न सन्ति। प्राचीनभारतीयैः मनीषिभिः ज्ञानस्य स्वरूपं, मनसः क्रिया, भाषायाः भूमिका, तर्कप्रक्रिया, स्मृतिनिर्माणं, प्रज्ञा विकासस्य विषये गभीरतया चर्चाः कृताः सन्ति। एते विचाराः अस्माकं वेदेषु, उपनिषत्सु, दर्शनेषु, व्याकरणशास्त्रे, मीमांसायाम्, आयुर्वेदे, भारतीयज्ञानपरम्परायाः अन्येषु च विविधेषु शास्त्रेषु विस्तरेण उपलब्धाः सन्ति। अतः मनुष्यस्य बाह्यजगतः अनुभवान् यथा मानसिकप्रक्रियया अर्थपूर्णरूपेण ग्रहणं, विश्लेषणं, व्याख्यानं च क्रियते, सा प्रक्रिया संज्ञानप्रक्रिया इति कथ्यते। एषा प्रक्रिया मानवजीवनस्य व्यवहार, निर्णय, भावबोध, सामाजिकसम्बन्ध, नैतिकचिन्तनानां मूल आधाररूपेण कार्यं करोति। अधुना अयं प्रश्नः भवति, यदा छात्रः कक्षां किमपि पठति, शृणोति वा पश्यति, किं झटिति एव तस्य सम्यक् बोधः भवति? समेषां शब्दानाम् अर्थज्ञानं झटिति एव भवति? यदि कोऽपि छात्रः श्लोकं पठति तर्हि श्लोकस्य सर्वमपि विषयं तस्य बोधगम्यं भवति? तर्हि कथं भवति? किं तत्र कापि प्रक्रिया भवति अथवा केवलं व्याख्यानं पठित्वा तेषां बोधः भवति? अयं प्रश्नः अधुना अस्ति। केवलं व्याख्यानेन बोधनं भवति, यावत्पर्यन्तं छात्रस्य बोधनम् आन्तरिकं न भवति, यावत्पर्यन्तं स विषयस्य विषयम् आत्मसात् न करोति, तावत्पर्यन्तं तस्य बोधः न भवति। अतः तत्र एका प्रक्रिया प्रचलति, तस्य बोधः सामान्यरूपेण न भवति, तत्र काचित् संज्ञानात्मकप्रक्रिया प्रचलति, यया प्रक्रियया तस्य बोधः भवति। एवं शास्त्राणां विषये अपि समान चिन्तनम् अस्ति। शास्त्रेषु शास्त्रे प्रतिपादितविषयाणां बोधः भवतु, दर्शने प्रतिपादितविषयाणां बोधः तथैव भवति। कस्यापि विषयस्य बोधः मानसिकप्रक्रियां विना न सम्भवति। उदाहरणतया अधुना यदि रघुवंशं स्वीकुर्मः, तत्र श्लोकं यदि पठति छात्रः, तर्हि केवलं मङ्गलाचरणश्लोकं पश्यामः चेत् तत्र वागार्थविव सम्पृक्तौ वागार्थप्रतिपत्तेः जगतपितरौ वन्दे पार्वती परमेश्वरौ। तत्र श्लोक यदा अध्यापकः पाठयति, श्लोकं श्रुत्वा तत्र संज्ञानात्मकप्रक्रिया छात्रेषु झटिति एव आरभते। तत्र का संज्ञानप्रक्रिया प्रचलति इत्युक्ते प्रथमं ग्रहणं भवति। तत्र वाक् अर्थः इत्यनयोः भाषिकग्रहणं भवति। प्रथमं वाक्, तदनन्तरम् अर्थः इत्यनयोः पृथक् सम्प्रत्ययं सः स्वीकरोति। अनन्तरम् अवधानं, पाठकस्य वा छात्रस्य अवधानं वाक् अर्थयोः सम्बन्धे केन्द्रितं भवति। अनन्तरं सम्बन्धस्थापनं, वाक् अर्थयोः अभिनवभावसम्बन्धस्य बोधः भवति। अनन्तरम् एकीकरणं करोति। एकीकरणं कथं करोति इत्युक्ते पृथग्भूतयोः वाक् अर्थयोः एकीकृतसम्प्रत्ययस्य निर्माणं भवति। अनन्तरम् अर्थनिर्माणं, छात्रः शब्दानां परस्परसम्बन्धं ज्ञात्वा तेषां समग्र अर्थं करोति। एवं च वाक् अर्थसम्बन्धयोः पार्वतीपरमेश्वरसम्बन्धेन उपमितः भवति, तत् सम्प्रत्यात्मक स्थानान्तरणं भवति। अनन्तरं भावात्मकमूल्याङ्कनं करोति। वन्दे इत्यनेन शब्देन श्रद्धा, आदरः, भक्ति च उत्पद्यते। अत्र यदि सम्यक्तया पश्यामः, एका संज्ञानप्रक्रिया कथं भवति इत्युक्ते प्रथमं शब्दग्रहणं भवति, अनन्तरम् अवधानं भवति, अनन्तरं वाक् अर्थसम्बन्धः बोधः भवति, एकीकरणं भवति, अर्थनिर्माणं भवति, उपमानसम्बन्धबोधः भवति, भावात्मकमूल्याङ्कनं भवति, नमस्कारभावः भवति। अत्र वागार्थविव
इति उपमा माध्यमेन कविः अमूर्तस्य वाक् अर्थसम्बन्धस्य मूर्ततरं पार्वतीपरमेश्वरसम्बन्धेन बोधं कारयति। अतः उपमा केवलं काव्यसौन्दर्यस्य साधनं नास्ति, अपि तु पाठकस्य अर्थग्रहणं सौविध्याय एकं संज्ञानात्मकतन्त्रमिव कार्यं करोति। एवं श्लोकस्य अध्ययनं केवलम् उपमा अस्ति अतः सौन्दर्यम् अस्ति इति न भवेत्, अपि तु उपमा पाठकस्य मनसि कथं अर्थं निर्माति, सम्बन्धं कथं स्थापयति, भावं कथम् उत्पादयति इति प्रश्नानाम् उत्तरं संज्ञानात्मकविश्लेषणेन ज्ञातुं शक्यते। एवं रूपेण प्रत्येकश्लोकस्य अस्माभिः बोधः कर्तुं शक्यते। अतः शिक्षकशिक्षादृष्ट्या संस्कृतवाङ्मये प्रतिपादिताः एते विचाराः विशेषतया महत्त्वपूर्णाः सन्ति। व्याकरणपरम्परा अस्मान् बोधयति यत् भाषा अधिगमस्य प्रमुखं साधनमस्ति, अतः शिक्षकस्य भाषा स्पष्टा भवेत्। मीमांसापरम्परा अस्मान् केवलं कण्ठस्थीकरणस्थाने व्याख्यां, प्रश्नकरणं, तर्कं, चिन्तनं कर्तुं प्रोत्साहयति। आयुर्वेदः अपि बोधयति प्रभावी अधिगमस्य मानसिकस्वास्थ्येन, भावात्मकसन्तुलनेन, स्वस्थजीवनशैल्या च सम्बन्धः अस्ति। अतः शिक्षा केवलं बौद्धिकविकासपर्यन्तं सीमिता न स्यात्, अपि तु छात्राणां शारीरिक मानसिकं सर्वाङ्गीणविकासं भवेत्। अतः एते सर्वे विचाराः मिलित्वा भारतीयशिक्षायाः समग्रदृष्टिं प्रतिपादयन्ति। यथार्थशिक्षायां ज्ञानं, भाषा, तर्क, स्मृति, नैतिकता, स्वास्थ्यं, प्रज्ञा च समन्वितरूपेण मानवव्यक्तित्वस्य विकासं साधयन्ति। अधुना प्रश्नः अस्ति, वेदेषु, उपनिषत्सु, दर्शनेषु, आयुर्वेदे च प्रतिपादितानां संज्ञानसम्बन्धानां विचाराणां साम्प्रतिककाले किं महत्त्वम् अस्ति इत्युक्ते अहम् अत्र वक्तुम् इच्छामि। वस्तुतः मानवमनसः जटिलानां प्रश्नानां समाधानम् एकेनैव शास्त्रेण कर्तुं न शक्यते। आधुनिकं संज्ञानविज्ञानमपि मनोविज्ञानस्य, स्नायुविज्ञानस्य, भाषाविज्ञानस्य, दर्शनस्य, सङ्गणकविज्ञानस्य, आर्टिफिशियल् इण्टेलिजेन्स्, मानवशास्त्रस्य, शिक्षाशास्त्रस्य समन्वयेन विकसितम् अस्ति। अतः अस्मिन् सन्दर्भे संस्कृतवाङ्मयं भवति अमूल्यं बौद्धिकस्रोतः। एतद् आधुनिकमनोवैज्ञानिकपद्धतीनां विकल्पः न च प्राचीनसिद्धान्ताः आधुनिकवैज्ञानिकसिद्धान्तानां प्रत्यक्षसमतुल्याः इति स्वीकरणीयम्, अपि तु संस्कृतग्रन्थाः सम्प्रत्ययात्मकप्रतिमानानि, विश्लेषणात्मकदृष्टयः, तात्विकविचाराणि च प्रददाति, ये आधुनिकसंज्ञानविज्ञानस्य अधिगमस्य च चर्चाम् अधिकां समृद्धां कर्तुं शक्नुवन्ति। अतः भारतीयज्ञानपरम्परायाः आधुनिकविज्ञानस्य च समालोचनात्मक, तुलनात्मक, वैज्ञानिकश्च संवादः भविष्यस्य अनुसन्धानाय अत्यन्तं महत्त्वपूर्णम् अस्ति। भारतीयज्ञानपरम्परा अस्मान् बोधयति यत् ज्ञानस्य विभिन्नाः शाखाः परस्परं सम्बन्धाः सन्ति। अतः संस्कृतवाङ्मये संज्ञानप्रक्रियाणाम् अध्ययनम् आधुनिकैः विविधैः शास्त्रैः सह सार्थकं सम्बन्धं स्थापयितुम् अवसरं प्रददाति। शिक्षा मनोविज्ञानम्, अवधानं, स्मृतिम्, अभिप्रेरणाम्, अधिगमम्, उच्चस्तरीयचिन्तनं च प्रतिपादयति। एतेषां विषयाणां चर्चा योगपरम्परायां चित्तम्, एकाग्रता, अभ्यास इत्यादीनां सम्प्रत्यानां माध्यमेन दृश्यते। विशेषतः एकाग्रचित्तता, निरन्तर अभ्यासः च प्रभावी अधिगमस्य महत्त्वपूर्णो आधारो स्तः। मनसः दर्शनम् अथवा चेतनादर्शनं चेतनायाः स्वरूपं, मनसः आत्मनश्च सम्बन्धम् अध्ययनं करोति। एते प्रश्नाः उपनिषत्सु, वेदान्ते च प्रमुखतया चर्चिताः सन्ति। भाषाविज्ञानं भाषा कथं ज्ञानस्य प्रतिनिधित्वं करोति, अर्थः कथं निर्मीयते इति विषयान् अध्येति। अस्मिन् सन्दर्भे पाणिनीयव्याकरणं, भर्तृहरेः वाग्दर्शनं विशेषमहत्त्वपूर्णे स्तः। यतोहि पाणिनीव्याकरणस्य नियमबद्धता, भर्तृहरेः स्फोटसिद्धान्तः, भाषा, अर्थ, संज्ञानप्रक्रिया च इति एतेषां सम्बन्धस्य गभीरं विवेचनं प्रस्तुतयति। आर्टिफिशियल् इण्टेलिजेन्स् तर्कप्रक्रियायाः, भाषाप्रक्रियायाः, ज्ञानप्रतिनिधित्वस्य च सङ्गणकीयप्रारूपं निर्माणे सहायकं करोति। यद्यपि कृत्रिम प्रज्ञा सङ्गणकीयपद्धतीनां माध्यमेन कार्यं करोति, तथापि पाणिनीव्याकरणस्य तार्किकरचना, न्यायदर्शनस्य प्रमाणमीमांसा इत्यादयः विषयाः सङ्गणकीयभाषाविज्ञानस्य ज्ञानप्रतिनिधित्वस्य च क्षेत्रे तुलनात्मक अनुसन्धानाय प्रेरणां ददाति। तथैव न्यूरोसैन्स्, स्नायुविज्ञानम् इति अस्ति, तद् स्मृतिम्, अवधानं, संज्ञाननियन्त्रणं च अनुभवजन्यवैज्ञानिकपद्धत्या अध्येति। संस्कृतग्रन्थेषु प्रयुक्ताः दार्शनिकपद्धतयः आधुनिक वैज्ञानिकपद्धतिभिः भिन्नाः सन्ति, तथापि
एकाग्रता, मानसिक अनुशासनं, स्मृति इत्यादीनां तत्र विद्यमानं विश्लेषणं, तुलनात्मक अनुसन्धानाय महत्त्वपूर्णां दृष्टिं दातुं शक्नोति। अतः संस्कृतवाङ्मयं प्राचीनज्ञानस्य आधुनिकविज्ञानस्य च मध्ये स्पर्धां न करोति, अपि तु संवादस्य सेतुं निर्माति। एषः संवादः भारतीयज्ञानपरम्परायाः गाम्भीर्यं सम्यक् अवगन्तुम् आधुनिकसंज्ञानविज्ञानस्य नूतनान् अनुसन्धानमार्गान् अन्वेष्टुं च सहायकः भवितुमर्हति। शिक्षाशास्त्रस्य अध्यापकत्वेन सर्वाधिकमहत्त्वपूर्णपक्षः शिक्षकशिक्षायाः प्रासङ्गिकता वर्तते। शिक्षा केवलं सूचना सम्प्रेषणं नास्ति, तत्र चिन्तनशीलता, उदारदायित्वसम्पन्नं समर्थमानवस्य निर्माणम् अस्ति। अतः प्रत्येकं शिक्षकस्य कृते संज्ञानप्रक्रियाणाम् अवबोधः आवश्यकः अस्ति। यतोहि भारतीयज्ञानपरम्परायाम् अद्यापि प्रासङ्गिका बहवः शैक्षिकाः सिद्धान्ताः सन्ति। यथा अवधानम्, अधिगमस्य आरम्भः अवधानात् भवति। छात्रः सार्थकं ज्ञानं निर्मातुं न शक्नोति। अतः योगपरम्परायाः एकाग्रतायाः, मानसिक अनुशासनस्य महत्त्वं भवति। द्वितीयं भवति चिन्तनं। सार्थक अधिगमस्य अधिगमाय केवलं श्रवणं पर्याप्तं नास्ति, परन्तु वेदान्तपरम्परायाः श्रवणमनननिधिध्यासनम् इति प्रक्रिया बोधयति यत् ज्ञानं श्रवणेन आरभ्यते, मननेन परिपक्वं भवति, निधिध्यासेन च अन्तःकरणे दृढतया प्रतिष्ठितं भवति। तर्कशक्ति, न्यायपरम्परा छात्रेभ्यः प्रश्न कर्तुं, विश्लेषणं कर्तुं, प्रमाणानि परीक्षितुं, सम्यक् ज्ञानं मिथ्याज्ञानात् पृथक् कर्तुं च प्रेरयति। एषा समालोचनात्मकचिन्तनशक्तिः उच्चशिक्षायाम् अत्यावश्यकः अङ्गः अस्ति। भाषा ज्ञानस्य सङ्घटनस्य सम्प्रेषणस्य प्रमुखं माध्यमम् अस्ति। व्याकरणपरम्परा दर्शयति यत् भाषायाः स्पष्टता चिन्तनस्य स्पष्टतां जनयति। अनन्तरं स्मृतिः, संज्ञानप्रक्रियायां स्मृतेः महत्त्वपूर्णं स्थानम् अस्ति। भारतीयपरम्परायां पुनरावृत्तिः, पाठः, उच्चारणं, मननम्, अभ्यासः इत्यादिभिः स्मरणशक्तेः विकासः क्रियते स्म। आधुनिकशिक्षा एतानि साधनानि तादृशरूपेण न स्वीकरोति चेदपि सक्रियसहभागिता, निरन्तर अभ्यासः, अर्थपूर्ण अधिगमस्य, स्थायी अधिगमस्य आधारः इति सिद्धान्तः अद्यापि प्रासङ्गिकः अस्ति। अनन्तरं प्रज्ञा, संज्ञानस्य चरं लक्ष्यम् अस्ति। केवलं सूचनानां सञ्चयः नास्ति, परन्तु प्रज्ञाः विकासः। प्रज्ञा नाम ऋतम्भरा प्रज्ञा, यथा योगशास्त्रे उक्तम् अस्ति। यतोहि संस्कृतवाङ्मयं ज्ञानसञ्चयस्य परिपक्वबोधस्य च मध्ये स्पष्टं भेदं दर्शयति। अतः शिक्षकः सम्यक्तया एतद् जानीयात्। एते सिद्धान्ताः राष्ट्रियशिक्षानीतेः यानि उद्देश्यानि सन्ति तैः उद्देश्यैः सह अपि सुसम्बन्धाः सन्ति। नीतिः किं वदति? समग्रशिक्षा, बहुविषयक अधिगमं, समालोचनचिन्तनम्, अनुभवाधारितशिक्षणं, नैतिकमूल्यानि, भारतीयज्ञानपरम्परायाः समावेशः। एतदेव यदि अध्ययनं वयं करिष्यामः तर्हि प्रोत्साहनं भविष्यति। अतः संस्कृतवाङ्मये निहिताः संज्ञानसम्बन्धाः विचाराः आधुनिकशिक्षायाः विशेषतः शिक्षकस्य कृते न केवलम् ऐतिहासिकदृष्ट्या अपि तु व्यावहारिकतया अपि अत्यन्तं प्रासङ्गिकाः सन्ति। अन्तिमे एतद् वक्तुम् इच्छामि यत् भारतीयज्ञानपरम्परा केवलं सांस्कृतिकगौरवस्य विषयः न अपि तु न तु आधुनिकविषयस्य विकल्पः, अपि तु सा समृद्धा बौद्धिकपरम्परा अस्ति, यस्याः सिद्धान्ताः समालोचनात्मकतया, तुलनात्मकतया, वैज्ञानिकदृष्ट्या च परीक्षितुं शक्यते। संस्कृतवाङ्मये संज्ञानात्मकप्रक्रियाणाम् अध्ययनं भारतीयज्ञानपरम्परायाम् आधुनिकसंज्ञानविज्ञानस्य मध्ये सार्थकसंवादस्य अवसरं ददाति। एषः संवादः उभयोरपि ज्ञानपरम्परयोः समृद्धये सहायकः भवितुमर्हति। तत्र अद्य कृत्रिमबुद्धिमत्ता वा कृत्रिमप्रज्ञा क्षणमात्रेण सूचनाः उत्पादयितुं शक्नोति, एतद् निश्चप्रचं। किन्तु प्रज्ञा, विवेकः, सृजनशीलता, नैतिकदायित्वबोधः तत्र इमे गुणाः तत्र न भवन्ति। अतः मानवस्य इमे गुणाः विशिष्टसम्पदः भवन्ति। संस्कृतवाङ्मय एतान् गुणान् बुद्धि, प्रज्ञा, विवेक, मेधा इत्यादिभिः निरन्तरं प्रतिपाद्यते। यतोहि भारतीयवाङ्मये बुद्धेः भेदः अस्ति। आधुनिकाः बुद्धेः भेदः तथैव न कुर्वन्ति यथा भारतीयः अस्ति। धी बुद्धि, मेधा, प्रज्ञारूपेण सामान्यरूपेण अधुना यदि शिक्षाप्रक्रियां पश्यामः केवलं धी एव अस्ति, सूचनाप्राप्तिः एव। केचन एव छात्राः भवन्ति ते बुद्धेः प्रयोगं करोति, परन्तु मेधा प्रज्ञायाः तु
अवसरः एव नास्ति। अतः भविष्ये मम अनुसन्धाने संस्कृतवाङ्मयं शिक्षामनोविज्ञानेन संज्ञानविज्ञानेन भाषाविज्ञानेन शिक्षकशिक्षा समन्वयं संस्थाप्य अन्तःशास्त्रदृष्ट्या अध्ययनं कर्तुम् इच्छामि। एतादृशम् अनुसन्धानं पाठ्यक्रमविकासे अभिनवशिक्षणपद्धतिषु संज्ञान अधिगमरणनीतिषु भारतीयज्ञानपरम्परायाः उच्चशिक्षायां समुचितसमावेशे च महत्त्वपूर्णं योगदानं दास्यति। अन्ते चाणक्यनीतेः एकेन प्रसिद्धेन श्लोकेन स्ववक्तव्यं समापयामि। यतोहि अनन्तं शास्त्रं बहुला च विद्या अल्पस्य कालः बहुविघ्नता च यत् सारभूतं तदुपासनीयं हंसो यथा क्षीरमिव अम्बुमध्यात्। धन्यवादाः। जयतु संस्कृतं, जयतु भारतम्।